नमो नमः। इदानीं वयं स्नातकोत्तर पाठ्यक्रमे ज्योतिष गणित विषये एकादशं पत्रं पठिष्यामः। अस्मिन् अध्ययने पाठे भवतां स्वागतं वर्तते। एषः पाठः एकोनत्रिंशात्मकः वर्तते। एतत् पत्रं सिद्धांत तत्व विवेकेन विवेक ग्रंथेन प्रथम खंडात् सिद्धांत तत्व विवेकात् प्रथम खंडात् संग्रहीतं वर्तते। अस्मिन् पाठे वयं ग्रहाणां वक्रत्वं पठिष्यामः। अर्थात् अस्मिन् पाठे ग्रहाणां वक्रत्व प्रतिपादितमस्ति। तर्हि कथं ग्रहाणां वक्रत्वं आयाति, कथं तस्य साधनं भवति, कीदृशं तस्य स्वरूपं भवति, वस्तुतः वक्रेण इति कः आशयः भवति इत्येतेषां समेषां प्रश्नानां अत्र परिज्ञानं भविष्यति। इदानीं वयं पाठस्य यानि उद्देश्यानि सन्ति तानि अपि ज्ञास्यामः। तत्र अस्य पाठस्य अध्ययनेन वयं ग्रहाः वक्रगतित्वं कथं प्राप्नुवन्ति, किं तत्र कारणमस्ति इति ज्ञास्यामः। तद्वदेव ग्रहाणां वक्रारम्भः कदा भवति, वक्रत्यागः च कदा भवति, तत्र केन्द्रांशः कथं भवन्ति इत्येतेषां समेषां प्रश्नानाम् अपि ज्ञानं तत्र भविष्यति। तत्र कदा वक्रः नास्ति इत्येतेषां समेषां लक्षणं कीदृशं भवति इति अपि वयं ज्ञास्यामः। कमलाकरभट्टमतेन वक्रत्वहेतु कीदृशं कथितमस्ति, कमलाकरस्य कीदृशं तत्र उदाहरणमस्ति इत्यपि वयं तत्र ज्ञास्यामः। श्रीपतिमहोदयेन विदुषा ग्रहाणां वक्रता प्रतिपादने किं कथितं, तस्य किं मतमस्ति इत्यपि वयं तत्र परिज्ञानं करिष्यामः। ब्रह्मगुप्तमतेन ग्रहाणां वक्रत्व कथं निरूपितं भवति, वक्रत्वं कथं साधितं भवति, वक्रत्वं कीदृशं कथितं भवति इत्येतेषां समेषां प्रश्नानाम् उत्तरमपि वयं ज्ञातुं शक्नुमः। इदानीं वयं पाठस्य परिचयं प्राप्स्यामः। किं वक्रं, किं वक्रत्वं भवति, किं न भवति, तत्र अस्मिन् पाठे स्पष्टस्वरूपं प्रदर्शनार्थं वक्रावक्रलक्षणप्रतिपादनम् इति विषयः सम्यक्तया प्रतिपादितः वर्तते। एवं वक्रकेन्द्रांशमानमपि तत्र प्रतिपादितं वर्तते। तत्र वक्रहेतुकथनम् अर्थात् वक्रत्वं कथं भवति, तस्य कारणं किं भवति, माध्यमः कः भवति इत्यपि कमलाकरस्य अनुसारेण तत्र सम्यक्तया सोदाहरणं तत्र प्रतिपादितं वर्तते। सूर्यसिद्धान्तग्रन्थानुसारेण ग्रहाणां कति गतयः भवन्ति, अष्टधा गतयः के भवन्ति, तेषाम् अपि सम्यक्तया अत्र प्रतिपादनं वर्तते। इदानीं वयं सूर्यसिद्धान्ते ये अष्टगतयः सन्ति, अष्टधा गतयः सन्ति, तदपि ज्ञातुं प्रारभामः। तत्र सूर्यसिद्धान्ते उक्तमस्ति, वक्रातिवक्रा विकला मन्दा मन्दतरा समा तथा शीघ्रतरा शीघ्रा ग्रहाणाम् अष्टधा गति। अत्र दत्ताः ये शब्दाः सन्ति, पदानि सन्ति, तेषां पदानाम् अर्थमपि अवगमिष्यामः। वक्रा इत्यस्य आशयः भवति विपरीता, कीदृशं खलु, स्वाभाविकगतितः भिन्न दिग् प्रत्यहम् अपचि अपचनि अपचीयम् आनेति इति। अर्थात् ग्रहः यदा स्वाभाविक गतितः भिन्न दिक् गच्छन्ति एवं प्रतीयते तदा तत् वक्रा इति विपरीता इति कथ्यते। अतिवक्रा किं, वक्रातिवक्रा विगताकला संख्या यस्या सा, विकला किं तदेव इति उच्यते, विगताकला संख्या यस्या सा, मध्यतुल्य एव इत्यस्य अर्थया। अर्थात् मन्दा किं, मध्यगतरे गतेः अल्पा वर्धिष्यमाणा रिज्वी, अर्थात् ऋजु साक्षात् गच्छति तदेव मन्देति। मन्दतरा किं, या मध्यगतेः अल्पा क्षीयमाणा च रिज्वी सा मन्दतरेति। समा अर्थात् साधारणी, मध्यगतिरेव, शीघ्रतरा अतिशयेन शीघ्रा, मध्यगतेः अधिका रिज्वी वर्धमाना तदेव शीघ्रतरा, शीघ्रा
मध्यगते अधिका ऋद्वी साक्षात् क्षीयमाणा इति अत्र ग्रहाणाम अष्टधा अर्थ अष्ट प्रकार का गतयः भवन्ति। तत्र वैशिष्ट्यम किम अस्ति ग्रहाणाम गतिनाम अष्ट अष्ट कथने किम वैशिष्ट्यम अस्ति तदपि अस्माभिः ज्ञातव्यम्। तत्र उच्यते तत्रात् शीघ्रा शीघ्राख्या मंदा मंदतरा समा ऋज्वीति पंचधा गेया या वक्रा साति वक्रगा। तत्र अष्ट गतयः यत्र उक्ताः सन्ति ताः गतय ते गतयः पंचधा पंचसु एव समीकृताः समाविष्टाः। तत्कथम इदानीं वयम् अवगमिष्यामः। तत्र उच्यते गतिभेदानाम् अष्टकेऽपि अतिशीघ्रा या गतिः सैव शीघ्राख्या अर्थात् अतिशीघ्रा अशीघ्रा च समे एव अवगन्तव्ये इति आशयः। एवमेव मन्दा या गति अस्ति सा मन्दतरा मध्ये एव गणनीया। समा अर्थात् एकरूपा मध्या या गति अस्ति उक्तक्रमात् शीघ्रा शीघ्रतरा मन्दा मन्दतरा समेति। अर्थात् शीघ्रा शीघ्रतरा समा समेस्तः मन्दा मन्दतरा इत्येपि समेस्तः। पंचधा वस्तुतः मंदा शीघ्रा समा ऋज्वी सरला इति क्रमशः गतयः तत्र ज्ञेयाः। एवमत्र शीघ्रा मंदा समा विकला वक्रा इति पंचधा गतयः कथिताः सन्ति। वस्तुतः ग्रहाः स्वस्व कक्षायां स्वस्व गोले स्वस्व वृत्ते क्रमगताः एव गच्छन्ति। परन्तु स्थल विशेषे क्वचित् स्थान विशेषे कचा कदाचित् कश्चन मानवः अथवा भूवासिनः ये जनाः सन्ति तेषां कृते वक्रगतिका इव प्रतिभान्ति। एवं प्रतीयते यद् ग्रहः पुनः प्रत्यावर्तति। वस्तुतः एवं न भवति केवलं भूवासिभ्यः जनेभ्यः एव एवं प्रतीयते। गच्छन्ति तु क्रमशः ते स्वकक्षायामेव। अस्मिन् प्रसंगे नव्यमतानुसारं तत् प्रीत्यर्थं किञ्चित् इह विरच्यते अत्र लिखते। नवीनाः ये विद्वांसः सन्ति ते वदन्ति भूवश्चलने स्वीकृते भूसूर्ययोः मध्ये ससंकवीनां कक्षाः भवन्ति। अर्थात् यदा पृथ्वी चलति यदि वयं पृथ्वी चलति इति स्वीकुर्मः तर्हि पृथ्वी सूर्यस्य इत्यनयोः मध्ये ससांक अर्थात चंद्रः अर्थात बुधः कवि अर्थात शुक्रः इत्येतेषां त्रयाणां ग्रहाणां कक्षाः भवन्ति इति वयं जानीमः। एतत् कदा? यदा नवीन विदुषां मतानुसारेण पृथ्वी चलति इति मत्वा एषः सिद्धान्तः स्वीकृतश्चेत्। पुनः उपरिष्टात् कुज अर्थात भौमः इज्य अर्थात गुरुः अर्कि अर्थात शनिः तथा च नक्षत्राणां क्रमशः कक्षाः भवन्ति। तत्र तावत् चन्द्रस्य भुवं परितः भ्रमगतत्वात् तस्य वक्रा गतिः न भवति। यतो हि चन्द्रः पृथ्व्याः परितः भ्रमणं करोति अतः तस्य ग्रहस्य चन्द्रस्य वक्रा इति गतिः न दृश्यते। एवमेव भूसूर्यान्तर्गत्योः बुधशुक्रयोः सूर्यं परितः भ्रमणवशात् भूवासिनां कदाचित् तयोः वक्रा गतिः इत्यस्य आशयः कः? तत्र उच्यते एकम् अवगतं चन्द्रः यतोहि पृथिव्याः परिक्रमां करोति अतः तस्य गतिः वक्रा न दृश्यते। पुनः उच्यते बुध शुक्रौ यौ ग्रहौ स्तः तौ खलु सूर्यस्य परिक्रमां कुरुतः अर्थात् सूर्यं परितः ते भ्रमन्ति तौ ग्रहौ भ्रमतः अतः तस्य भ्रमणवशात् पृथ्वी वासिनः ये सन्ति अर्थात वयं ये मानवः स्मः ते कदाचित् तयोः ग्रहयोः अर्थात बुध शुक्रयोः वक्रस्वरूपं पश्यामः। इदानीं अस्मिन् पाठे ये पारिभाषिक शब्दाः सन्ति तेषां समेषां ज्ञानं प्राप्स्यामः। तत्र वक्रा इत्यस्य अर्थः किं? विपरीता अर्थात् स्वाभाविक गतितः भिन्न दिक् प्रतिगच्छन्ति इति तत्र दृष्टिः यदि पृथ्वीवासिनां भवति चेत्। अतिवक्रा किम्?
वर्धिष्यमाणा वक्र, अर्थात या वक्रा गति अस्ति सहितोपि शनि शनि वर्धिष्यमाणा अस्ति, अतः अति वक्रा कथ्यते अतिशयेन वक्र इति आशयः। विकलायितस्य आशयः किम्? विगता कला संख्या यस्या स विकला मध्यतुल्य एव इति अर्थः भवति अत्र, न अन्यत् किमपि। मन्दा किम्? मध्यगतेः अल्पा वर्धिष्यमाणा ऋज्वी एव मन्देति कथ्यते। गति दिनांतर स्पष्ट खगांतरम स्यात् गति स्पष्टा तत्समयांतराले इति तत् ज्ञानमस्ति। स्पष्ट खगः अर्थात स्पष्ट ग्रह एव स्पष्ट खगः इति कथ्यते। खम गच्छति यः सः ग्रह इव तस्य आशयः। एतद् वयम् अत्र पाठस्य वृत्तचित्रं दृष्ट्वा तत् अवगन्तुं प्रयासं करिष्यामः। तत्र मध्ये भूकक्षा अस्ति, तत्र मध्ये रविकक्षा, तस्मात् भई भूकक्षा, तत्र ग्रहाणां तत्र क्रमशः कक्षाः प्रदत्ताः सन्ति, तस्मात् भई गुरुः कक्षा अस्ति। इदानीं तत् सर्वं पश्यामः। प्रदर्शिते र इत्यस्य आशयः भवति रविः अर्थात् सूर्यः। तस्य सूर्यस्य उपरि पृथिव्याः कक्षा अस्ति, तस्याः एव नाम भूकक्षा अस्ति। ततः भुज इज्जार्कीणां, तस्मात् अर्थात् गुरोः शनेहे इति कक्षा भवति। अन्यतमस्य गुरोः कक्षा ततो नक्षत्र कक्षा भवति। अत्र यदा गुरुग्रहः भूसूर्यौ परितः भ्रवन् भुव आसन्नवर्ती भवति, तदा भूवासिनः तं वक्रम् इव पश्यन्ति। अत्र ध्यानं देयम्। गुरुः कदा वक्री भवति, जनः कदा गुरुं वक्रीव मन्यन्ते, तद् ध्यानं देयमस्ति। उच्यते तत्र यदा गुरु पृथिव्याः सूर्यस्य च अर्थात् अनयोः द्वयोः पृथिवी सूर्यस्य च परितः, अनयोः परितः सूर्यं परितः पृथ्वीं परितः यदा भ्रमणं करोति, कदाचित् सः पृथिव्याः समीपम् आगच्छति। सः भ्रमन् कदाचित् एवं प्रतिभाति, सः पृथिव्याः समीपम् आगतवान्, तर्हि तदा ते भूवासिनः तं वक्रम् अभवत् इति तस्य वक्रत्वं स्वरूपं पश्यति इति तस्य गुरोः वक्रत्वम् आसन् आशयः तत्र स्पष्ट अस्ति। तत्र मूलश्लोकः अपि प्रदत्तः अस्ति। यत्सावनेकेन दिनान्तरेण स्थितौ तु यौ स्पष्ट खगा विनस्य तदनन्तरं स्पष्ट गतिर्ग्रहस्य सूक्ष्मा भवेत् तत् समयान्तराले तत्राग्रिमः चेत् अधिकः तदा स्यात् वक्रो वक्रगोल्पो यदि वक्रगः स्यात् वक्रस्य मार्गस्य भवेत् प्रवृत्तौ सदैव खेटस्फुटगत्यभावः। अस्य एतयोः श्लोकयोः इदानीं सरलार्थ प्रदीयते। तत्र इनस्य अर्थात् सूर्यस्य, सावनेकेन अर्थात् दिनान्तरेण, सावनं दिनं कथ्यते। सूर्यस्य उदयात् अन्यस्मिन् दिवसे यदा उदयः भवति, उदयात् उदयं भानुः सावनम् इति दिनं कथ्यते। तर्हि यौ स्पष्टग्रहौ स्थितौ तत्तयोः यत् अन्तरं तत् तत् समयान्तराले मध्ये ग्रहस्य सूक्ष्मा स्पष्टगतिः भवति। अस्मिन् खलु पङ्क्तौ ग्रहाणां स्पष्टगतिः कथं भवति तत् उच्यते। उच्यते सूर्यस्य उदयात् उदयपर्यन्तं यत् ग्रहाणां स्पष्टस्वरूपं राशि अंश कला विकला इत्यादिकं प्राप्यते, तत्तयोः द्वयोः दिवसयोः यत् अन्तरम् आगच्छति तदेव खलु ग्रहस्य स्पष्टगतिः भवति। भास्कराचार्येण तत्र उक्तमस्ति, दिनान्तरस्पष्ट खगान्तरं स्यात् गतिस्फुटा तत् समयान्तराले, अर्थात् द्वयोः दिनयोः खगान्तरम् अर्थात् ग्रहाणाम् अन्तरमेव तत्र ग्रहाणां स्पष्टा गतिः भवति। अत्र चेदग्रिम दिनग्रहः अधिकः तदा ग्रहः वक्रगः मार्गो भवति। अत्र कथं ज्ञायते ग्रहः वक्री अस्ति अथवा मार्गी अस्ति? तर्हि तस्य चिह्नं दीयते। यदि अग्रिमे दिने ग्रहः अग्रे गच्छति अर्थात् तस्य अंशाः कलाः वा विकलाः वा अग्रे प्रतिगच्छन्ति गच्छन् दृश्यते,
एवं भाति प्रतिभाति अद्य ग्रह अस्मिन् अंशे अस्याम कलायाम अस्याम विकलायाम अस्ति द्वितीय दिवसे तस्मात् अधिकः अस्ति चेत् ग्रह वक्रतः मार्गी भवति। यदि च पूर्व दिने ग्रहात् अग्रिम दिने ग्रह अल्पः प्रतीयते अग्रे न गच्छति एवं प्रतीयते तदा स ग्रह वक्रं प्रति गच्छति इति। अतएव यदा ग्रहस्य गति शून्य भवति अर्थात् न वर्धते न न्यूना भवति न अल्पो भवति तदा वक्रारंभः अथवा मार्गारंभः स्यादिति। तत्र ध्यानं दातव्यं भवति ग्रह वक्री भवति अथवा मार्गी भवति। अधुना वयं वक्र केन्द्रांशान् अत्र ज्ञास्यामः। तत्र उच्यते कृतर्तु चन्द्रैः वेदेन्द्रैः शून्यत्रयकैर्गुणाष्टिभिः सररुद्रैश्चक्रशुद्धचल केन्द्रांशकैः कुजात् भवन्ति वक्रिणः तैस्तु स्वैः चक्राद्विशोधितैः अवशिष्टांस्तु केन्द्र रुझन्ति वक्रताम्। अस्मिन् श्लोके ग्रहाणां वक्रकेन्द्रत्वम् उक्तमस्ति। कुजः अर्थात् भौमः कृतर्तु चन्द्रैः अर्थात् पंचषष्ठी अधिक शत बुधा वेदेन्द्रैः अर्थात चतुश्चत्वारिंशत् अधिक शतम गुरुः शून्यत्रेकैः अर्थात भृगु गुणाष्टिभिः त्रिषष्ठिः अधिक शतम शनि शररुद्रैः अर्थात पंचदश अधिक शतम शीघ्र केन्द्रांशैः एते ग्रहाः वक्रत्वं प्रति गच्छन्ति। चक्रशोधितैः तैः एव स्वैः स्वकीयैः शीघ्रकेन्द्रांशैः ते ग्रहाः अर्थात् भौमादयः वक्रतां प्रति गच्छन्ति त्यजन्ति मार्गत्वं व्रजन्ति इत्याशयः। अत्र उपपत्ति उच्यते यत् केन्द्रांशेषु ग्रह वक्री वक्रत्वं प्रति जायते तत् केन्द्रकोटिज्या या एकं भवति तत्र स्पष्टशून्यं भवति स्वकेन्द्रं प्रति गच्छन्तः ग्रह शीघ्र ऊग इति कथ्यते। परंतु स्वकक्षायां ग्रहः शीघ्र केन्द्र ग्रह इत्यत्र यदा कोज्या फायति गुण्यते शीघ्र का इत्यनेन विभाज्यते तदा स्पष्ट केन्द्र ग गुणिते शीघ्र क तत्प्राप्यते शीघ्र केन्द्र ग गुणिते कोज्या फ अथ कोज्या फ इत्यत्र त्रिवर्ग अंगुणिते य अंगुणितम य शीघ्र का इत्यनेन विभाज्यते तदा स्प के गा गुणिते सत शीघ्र क तत्र शीघ्र गुणितम केन्द्र ग प्राप्यते त्री ऋणीकृत्य अंग या शीघ्र केन्द्र इत्यनेन विभाज्यते। स्प के गा गुणितम यदा शीघ्र क वर्ग तदा प्राप्यते शीघ्र के गा इत्यत्र त्रिगुणितम ऋणीकृत्य त्रिवर्ग ऋणीकृत्य अंग या अत शीघ्र क वर्ग अर्थात त्रिवर्ग तत्र अवर्गः योज्यते तदा ऋणीकृत्य द्विअङ्गया। अत्र सर्वं गणितीयं कार्यं दृष्ट्वा भवन्तः तद्विषयं सम्यक्तया अवगन्तुं शक्नुवन्ति। इदानीं अत्र यदा पश्यामः त्रिगुणितं त्रिवर्गगुणितं मध्यमग्रह गुणितं ऊगा अवर्गः विभाजितं अङ् अर्थात् ऊगा इत्यत्र यदा मागा योज्यते या अर्थात् एकं तत्र वयं वक्रकेन्द्रकोटिज्या प्राप्नुमः। अस्मिन् गणिते कार्ये वयं ग्रहाणां वक्रकेन्द्रांशाः अत्र प्रदर्शिताः सन्ति वक्रकेन्द्रकोटिज्यायाः साधनं कथमस्ति इत्यपि तत्र प्रदर्शितमस्ति तस्य ज्ञानेन भवन्तः तत् ज्ञातुं शक्नुवन्ति। इदानीं चापं खाङ्काच्युतं सत् वक्रकेन्द्रांशमानम् इति उच्यते। तत्र उच्यते वक्रगतः अपीन्द्रदिशं राहुवत् गच्छति ग्रहः भोगस्य अपचयात् प्रत्यक् वृद्धतता पातवन्नहि ग्रहानुलोमं निजकक्षिकायां रमन्नपि स्वमुखात् फुटोषौ स्वनीचमीतश्चलतीह वक्रात् दिको विलोमं शृणु तत्र युक्तिं भौमाधिकानां चलतुङ्गभुक्तिः सदाधिका मध्यभुक्तितोतः खगोनतुङ्गा परिकल्प्यकेन्द्रं तदाशु केन्द्रं भ्रमति स्वतुङ्गात् व्यस्तं त्रिभेस्य प्रतिमण्डलेन्त्य फलं युतो नो न युतं पदानि तद्वर्धमानं च खलकेन्द्रमुह्य
चलोच्चतः स्वाशु फल प्रसिद्धि। अग्रेपि उच्यते फलांतरस्यापचयोस्त्यभाव स्थानाच्च तस्यो भयतः सदैव एवं तथैवोपचयोन्त्य संज संज्ञफस्थलाच्चो भयतोस्त्यनार्षः। एतेषां श्लोकानाम् इदानीं सरलार्थः अत्र प्रदीयते तद्दृष्ट्वा पठित्वा श्रुत्वा भवन्तः आशयं ज्ञातुं शक्नुवन्ति। तत्र उच्यते स्पष्ट ग्रहः स्वकक्षायां संबंधि मेषादितः अनुलोम पूर्वाभिमुख क्रमागत्या भ्रमन् अपि असौ स्वनीचम् इति एव नीचम् अवलोक्य पृष्ठं गन्तुम् इच्छन् इव इह वक्री भूत्वा विलोमं पश्चिमाभिमुखं चलति। यथा भौमादयः ग्रहाः भौम गुरु शनीनां मध्यं भुक्तिता मंद स्पष्ट गतितः सदा चलतुंग भुक्तिः शीघ्रोच्च गतिः अधिका, अतः खगोन तुंग केंद्रम प्रकल्प्य तदाशु केंद्रम स्वतुंगात् भ्रमति। अर्थात यदि ग्रहः कक्षायां उच्च गति न स्यात् तदा स्वगत्यानुसारेण एव स ग्रहः भ्रमिष्यति, परन्तु उच्चस्थः ग्रहः ग्रहस्यापि ग्रहसाजात् गति दर्शनात् ग्रहोच्च गत्यन्तरुगत्या उच्चात् ग्रहश्चलति। तत्र येषां गतिः स्वोच्च गतितः न्यूनः भवति ते तु उच्चात् पृष्ठे उत्तरोत्तरं लम्बिता भवेयुः, तेन तत्र पदक्रमः विलोमेन गणनीयः। परन्तु उच्चात् पृष्ठतः कक्षा मध्य गतिर् यग्रे या रेखा प्रतिवृत्त सम्पातावधि उत्तरोत्तरं क्रमशः गतिफलस्य ह्रासः भवति। तत्र कक्षा मध्य गति तिर्यग रेखा प्रतिवृत्त संपाते गतिफलाभाव तत अधः पुनः शनैः शनैः गतफल वृद्धि भवति। अत्र तावत् प्रथम पदे मग्रा इत्यत्र फ योज्यते तदा स्पग्रा प्राप्यते, मग्रा विशेषे यदा फ विशेष इति योज्यते तदा स्पग्रा इति विशेष प्राप्यते, मगा इत्यत्र फ विशेष फ इति योज्यते तदा स्पा इति प्राप्यते। अत्र उत्तरोत्तरं कक्षा मध्यगतिर्यग्रेखोपरि फलवृद्धिदर्शनात् फलान्तरं धनम् एव, अतः मग ते इत्यनेन वृद्धि दीर्घं भवति स्पागा। परन्तु कखा मध्यगतिर्यग्रेखा प्रतिवृत्तसंपाते गतिफलाभावात् मग स्पागा अथ ततः अधस्तु मग्र इत्यत्र फ विशोध्यते तदा स्पग्रा प्राप्यते, मग्रा विशेषे यदि फ विशेष इति विशोध्यते तदा स्पग्रा इति विशेष प्राप्यते, एवमेव मगा इत्यत्र फ विशेष योजयित्वा फ विशेष यदा विशोध्यते तदा स्पगा इति प्राप्यते। अत्र उत्तरोत्तरं फलस्य ह्रासत्व दर्शनम् अतः तस्य दर्शनात् फलांतरं ऋणम् अतः मगा इत्यनेन लघु भवति स्पगा। परन्तु यदा मगा समो भवति फा विशोध्यते यदा फा विशिष्टम् तदा स्पागा इति शून्यम् अथ ततः अग्रे मागा इत्यनेन वर्धितं भवति फा विशिष्टम् तर्णीकृत्य फा अतः मागा इत्यत्र योज्यते फा ऋणीकृत्य फा विशिष्टम् तत्र मागा इत्यत्र ऋणीक्रियते फा विशिष्टम् इत्यत्र ऋणीकृतं फा स्पागा तत्र स्पष्टगते ऋणत्वात् ऋणगते प्रतिलोम रूपत्वात् ग्रहः वक्री जातः। सौरे तु मध्यम कक्षा वृत्त प्रतिवृत्त योगे फलांतरा भावः तत्र उपचयः। मृदुस्पष्ट गत्यधिक पूर्व मृदुस्पष्ट ग्रहः एव अग्रिमे मृदुस्पष्ट ग्रहः भवति। सततं पौ स्वस्व शीघ्र फल संस्कृतौ स्फुटौ अर्थात स्पष्टौ भवतः, तदनन्तरं स्पष्ट भुक्तिः पूर्व स्पष्ट ग्रहो नाग्रिम स्पष्ट ग्रह रूपा फलांतर संस्कृत मृदु भुक्ति समा तद्युत पूर्व स्पष्टः अधिस्पष्टः इत्युक्त्या सर्वत्र वासना सुगमा भवति। सा वासना यथा तत्राद्य पदे धन फल वृद्ध्या फलांतरं धन तद्युक्तं मृदुभुक्त्या आद्य स्फुटाधिक एवाग्रिम स्फुटः, परं तत्र फलांतरापचयात् अपचय एव तस्याधिक गताया। एवं द्वितीय पदेपि धन फलापचित्या फलांतर ऋण फलांतरं ऋणं तदून मृदुभुक्तिरेव स्फुटगत भुक्तिः,
तत्र यावदल्पत्वं मृदुभुक्तेः फलांतरस्य तावदुक्त पूर्व स्फुटाग्रिम स्फुटः रासक्रमेणाधिक एव फलांतरोपचया। अनन्तरं यदा फलांतरं ऋणं मृदुभुक्ति समं तदा तदंतरे स्फुट भुक्त्याभावात् पूर्वापरस्पष्टौ समौ भवतः। नीचासन्ने तत्र वक्रगति प्रारंभ तदग्रिमस्याल्पत्वात् यतो नीचं यावत् उपचयेन मृदु भुक्ताधिक करण फलांतरे शति मृदु गप्यून ऋण फलांतर रूप ऋण स्फुट भुक्त्या विहीन पूर्व स्फुट एवं अग्र स्फुटो अस्ति। फलांतरोक्त्या वत्तत्र ऋण स्फुट भुक्त्या उपचित्या नीचं यावत् न्यूनं यावत् एव अग्रिम स्फुटः पूर्व स्फुटः। अनन्तरं तृतीय पदेपि ऋण फल वृद्ध्या फलांतरं ऋणं मृदुगत्यधिकत्वात् मृदुगत्यूनितं सदृणमेवेति तत् स्फुट भुक्ता विहीन एवं आद्यो अग्रिमः स्यात्। अपचयेन ऋण फलांतरं यदा तन् भृगुगति समं तत्र तदंतरे स्फुट गत्याभावात् पुनः पूर्व श्रम एव अग्रिम स्फुट इति नीचासन्ने मार्गगति प्रारंभोपि तदग्रिमस्याधिकत्वात्। अनन्तरम् अपचयात् फलांतरं मृदुगतेः यदाल्पं तदा तदंतरे धपागा स्फुट भुक्त्या युक्तः पूर्व स्फुट एव अग्रिम स्फुटः। चतुर्थ पदेपि ऋण फल ह्राशात् धनग फलांतर युक्त मृदु भुक्ति रूप स्फुट भुक्त्या अधिक एव पूर्वोग्रिम इति फलांतर वृद्ध्या वृद्धिक्रमेण पूर्व स्फुटाधिकम् एवोत्तर स्फुटो वरीवर्ति। सूर्य सिद्धांते पितत्र उक्तमस्ति दूरस्थितः स्वशीघ्रोच्चात् ग्रह शिथिल रश्मिभिः सव्येतरात् कृष्ण तनुर्भवेत् वग्रगतिः तदा। अर्थात् कश्चिदपि ग्रहः यदा स्वशीघ्रोच्चात् दूरस्थितः त्रिभाधिकान्तरे अर्थात् स्वनीचोन्मुखे भवति तदा शिथिल रश्मिभिः शीघ्रोच्च देव करकलितं बिम्ब प्रोत्तरज्जुभिः सव्येतरा कृष्ण तनुः सव्येतरो वामभागः तत्राकृष्टा तनुः यस्यासौ तथोक्तः सन् वक्र गति विपरीत गति भवेत्। यदा ग्रह शीघ्रोच्चात्रिभाधिकांतरे भवति तदा शीघ्रोच्च कर्तिकाकर्षणवशात् वक्र गति भवति। यथोक्तमस्ति पूर्वमेव अस्मिन् श्लोके तद्भवन्तः तद्द्रष्टुं शक्नुवन्ति। एषः श्लोकः पूर्वोक्तमेव तस्य आशयं केवलम् अवगच्छन्तु। कृतर्तुचन्द्रैः अर्थात् चतुर्षष्टि अधिकं शतम् वेदेन्द्रैः अर्थात् चतुश्चत्वारिंशत् अधिक शतम् शून्यत्रिकैः अर्थात् त्रिंशत् अधिक शतम् गुणाष्टभिः अर्थात् त्रिषष्टि अधिक शतम् शरुरुद्रैः अर्थात् पञ्चदश अधिक शतम् एभिः चतुर्थांशुकेन्द्रैः चतुर्थे कर्मणि ये आशुकेन्द्रांशाः शीघ्रकेन्द्रभागाः तैः क्रमेण भूसुतादयः अर्थात् ग्रह भौमादयः ये ग्रहाः वक्रिणः वक्रगतयः भवन्ति तैः कथितैः स्वैः शीघ्रकेन्द्रांशैः चक्रात् अर्थात् भगणांशमानात् षष्ट्यधिक त्रिशतंशेभ्यः विशोधितैः अवशिष्टांशतुल्यैः शीघ्रकेन्द्रांशैः ते अर्थात् भौमित्यादयः ग्रहाः पञ्चग्रहाः अनन्तरं वक्रताम् अर्थात् वक्रगतित्वम् उज्झन्ति त्यजन्ति मार्गगतिका इति भवन्ति। अस्यां सारण्यां भौमादीनां वक्र मार्ग केन्द्रांशाः यथोक्तं पूर्वोक्तं दत्तमस्ति। यथा होमस्य वक्र केन्द्रांशाः सन्ति चतुर्षष्टि अधिक शतम् तथा च होमस्य मार्ग केन्द्रांशाः सन्ति षण्णवति अधिक शतम् एवमेव बुधस्य अस्ति वक्र केन्द्रांशाः चतुश्चत्वारिंशत् अधिक शतम् बृहस्पतेः वक्र केन्द्रांशाः त्रिंशत् अधिक शतम् शुक्रस्य वक्र केन्द्रांशाः त्रिषष्टि अधिक शतम् शनेः वक्र केन्द्रांशाः पञ्चादश अधिक शतम् एवमेव बुधस्य मार्ग केन्द्रांशः षोडश अधिक द्विशतम् बृहस्पतेः त्रिंशत् अधिक द्विशतम् शुक्रस्य सप्तनवति अधिक शतम् शनेः पञ्चचत्वारिंशत् अधिक द्विशतम्। वक्रारम्भे वक्रत्यागे गते सत्ता न विद्यते इत्युक्त वक्रारम्भकाले वक्रावसाने च ग्रहाणां स्पष्टागतिः मन्दस्पष्टागति समाभवति सा च शीघ्रोच्च गतिः स्पष्टकेन्द्रतः साम्ये सम्भवति। महत्वाच्छीघ्र परिधेः सप्तमे भृगभूसुतौ अष्टमे जीव ससजौ नवमे तु शनिश्चरः। शीघ्र परिधेः कुजादीनाम् अतः भौमादीनाम् अतः शीघ्र इत्यादि श्लोकोक्तस्य महत्वात् मंद परिधि अपेक्षया अधिकत्वात् शुक्रभौमौ सप्तमे शीघ्रकेन्द्रस्य सप्तमराशि वक्रत्वं त्यजते इति गुरुबुधौ अष्टमे अष्टमराशिम् अतः शीघ्रकेन्द्रे वक्रत्वं त्यजतः शनिश्चरस्तु नवम राशे वक्रतां त्यजति।
अत्र तृतीये पदे मन्दस्पष्टगति समा स्पष्टागतिर् भवति तदा वक्रत्यागः मार्गारम्भश्चेति कक्षा मध्यगतिर् तिर्यग्रेखा प्रतिवर्त सम्पातासन्ने मन्दस्पष्टगति समा स्पष्टागतिः भवति परञ्च तत्र गृहस्य शीघ्रफलमपि परम अवहितम् कक्षा मध्यगतिर्यग्रेखा प्रतिवर्त सम्पाते अर्थात् तृतीये पदे शीघ्र केन्द्रांशाः सप्तति अधिक द्विशतम् परम फलम् एतेन यथा यथा परम फलस्य वृद्धि तथा तथा केन्द्रमानं नवरास्यल्पं भवेत् अतेव यस्य परमं फलम अल्पं तस्य नवरासितुल्ये शीघ्र केन्द्रे मार्गारम्भ एवं उत्तरोत्तर अधिक परम फले अल्प शीघ्र केन्द्रे मार्गारम्भ सिद्धा अथ व्यासार्ध परिधयोः तुल्य संबंध दर्शनात् परम फलस्थाने तदुत्पन्न शीघ्र परिधेः ग्रहणम् परम फलज्योत्पन्न वृत्तस्य शीघ्र परिधिरिति अतः यथा यथा शीघ्र परिधि अधिकः तथा तथा अल्पे केन्द्रांशे मार्गारम्भः युक्तं भवति ब्रह्मगुप्तानुसारेण उक्तं आज्ञष्टभिः अर्थात् 63 अधिक 100 ऋषुमनभिः अर्थात् 45 अधिक 100 सरसूर्ये अर्थात् 25 अधिक 100 ऋषु रसेन्दुभिः अर्थात् 65 अधिकं 100 स्त्रीभवैः अर्थात् 13 अधिकं 100 शीघ्रान्तकेन्द्रभागैर्भौमादीनां भवति वक्रत्वम् बटेश्वरेण उक्तमस्ति रामाष्टभिः अर्थात् 63 अधिक 100 क्षितिसुतचलकेन्द्रभागैर्वक्रेन्दुजोक्षमनुभिः इत्यस्य अर्थं 45 अधिक 100 गुरुरंग सूर्य अर्थात 26 अधिक 100 शुक्र सरर्तु शशिभि अर्थात 65 अधिक 100 शनि अग्नि रुद्र अर्थात 13 अधिक 100 तो कुह चतुरैः कुटिला कथिता स्वास्थ्यमेभि लल्लाचार्येण उक्तमस्ति गुण नृपतिभि अर्थात 63 अधिक 100 बाणाध्येकै अर्थात 45 अधिक 100 सराक्ष निशाकरी अर्थात 25 अधिक 100 सर रसकुभि अर्थात 65 अधिक 100 विश्वक्ष्माभिलवैः अर्थात 13 अधिक 100 एतत् केन्द्रजः उक्तमस्ति भवति नियतं वक्रारम्भः कुजादिनभः सदा पुनरपि भवेत् वक्रत्यागः चितैश्चुभमण्डलात् अत्र भौमादिग्रहाणाम् अत्र सिद्धान्तः कथितः आर्यभट्टेन किं कथितम् चल केन्द्रांशा यतला अर्थात 63 अधिक 100 कढणा अर्थात 45 अधिक 100 पठमा अर्थात 25 अधिक 100 तत्तता अर्थात 66 अधिक 100 कपिला अर्थात 13 अधिक 100 वक्रारम्भे भौमात् मार्गागतनात् 60 अधिक 300 अंशानां परित्यागः भवति इदानीं क्षेत्रेण भवन्तः भौमादीनां वक्रकेन्द्रांशः क्रमशः भौम बुध बृहस्पति शुक्र शनीनाम् एते अंशाः प्रदत्ताः सन्ति तद्वदेव भौमादीनां मार्गकेन्द्रांशाः भौम बुध बृहस्पति शुक्र शनीनाम् क्रमशः प्रदत्तमस्ति तद्दृष्ट्वा भवन्तः तत्सर्वम् अवगन्तुं शक्नुवन्ति इदानीम् अस्य पाठस्य सारांशः स्मार्यते तत्र विपरीता एव गति वक्रत्वेन प्रतिपादिता अस्ति अर्थात् स्वाभाविकगतितः भिन्न दिक् यदा ग्रहः प्रतीयमानाः भवन्ति तदा वक्रत्वं प्रतीयते ग्रहाणाम् अष्टधा गति कथिता एव अस्ति सूर्य सिद्धान्ते तद्भवन्तः जानन्ति एवमेव भौमादीनां ग्रहाणां क्रमशः वक्रकेन्द्रांशः बहुधा तत्र उपरि उक्ताः सन्ति तदपि भवन्तः वक्रकेन्द्रांशः मार्गकेन्द्रांशः जानन्ति एव अनेन पाठेन एतत् सर्वं ज्ञातवन्तः धन्यवादाः शुभकामनाः